सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। गावः लोके पूज्याः भवन्ति। गोषु वासेन ममापि गौरवं वर्धेत इति विचिन्त्य लक्ष्मीदेवी कदाचित् गवां समूहम् उपसर्प्य स्वपरिचयम् उक्त्वा प्रार्थितवती, अहं भवतीषु वासं कर्तुमिच्छामि, तदर्थम् अनुज्ञा दातव्या इति। तदा गावः उक्तवत्यः, पूज्ये, भवती पूजार्हा अस्ति इति तु सत्यमेव, किन्तु चञ्चलत्वेन भवत्याः उपख्यातिः अपि अस्ति। येषु भवती निवसेत् ते गर्वयुक्तं व्यवहारं कुर्वन्ति इति प्रवादः अपि श्रूयते, अतः भवत्यै आश्रयं दातुं न इच्छामः वयम् इति। अनाहूतः सन् यः उपस्थितिः भवति तस्य गौरवं नश्यति इति वचनं श्रूयते लोके। मम सा एव दशा जाता, मां प्राप्तुं सर्वे इच्छन्ति, प्रयतन्ते च, अतः मम तिरस्कारः न उचितः, लक्ष्मीः अवदत्। वयं भवतीं न तिरस्कुर्मः, अस्माकम् आश्रयणं मास्तु इति एतावत् एव वदामः, भवत्याः आशीर्वादम् इच्छामः वयम्। भवत्यः गुणवत्यः परोपकारशीलाः च, लोके महान् आदरः अस्ति भवतीनां विषये, अतः कस्मिंश्चित् अङ्गे वासाय अवसरः दीयताम्। शरणागता अस्मि अहम्, शरणागतरक्षणं भवतीनां कर्तव्यम् एव ननु? अस्तु नाम, शरणागतानां रक्षणं कर्तव्यमेव, अतः भवती गोमूत्रे गोमये च वासं कर्तुम् अर्हति, तेन गोमय-गोमूत्रयोः महत्त्वम् इतोपि वर्धेत। लक्ष्मीः एतत् अङ्गीकृतवती, तस्मात् एव दिनात् तया गोमूत्रे गोमये च वासः आरब्धः।